सर्वेभ्यः नमो नमः। सुप्रभातं च। अथ भारतीयनाट्यशास्त्रे ध्रुवाविधिः नाम 32तम अध्याये अत ऊर्ध्वं प्रवक्ष्यामि शीर्षकाणां तु लक्षणम् आद्यमन्त्यं तृतीयं च पञ्चमं सप्तमाष्टमे गुरूणि यस्यापादे तु साश्येनि प्रकृतौ यथा सागरं समुद्धून्वन् रवमिव लघुगतिरभिभवति पर्गतां समाघ्नन् तरुषु च जनयति भयमतुलं रेणुजालमुक्षिपन् दिवसकरकिरणोपकलितो बोधयन् प्रजासु कामं विचरति वरतनुसुखवपनः प्रकृत्यां पञ्चमान्त्ये तु हृष्टमेकादशे गुरु द्वादशं चेदि विज्ञेयं नामतश्च पला यथा मुनिगणमण्डलीवन्दिततेजा विधूयतिमिरपडं कमलवनानि विबोधयन् ग्रहगणपरिगणितः भुजगसहस्रविबद्धपार्श्वो वितप्तकनकवपुरुदयति सम्प्रति तापितलोको वरतनुदिवसकरः पञ्चत्वादो यत्र तु दीर्घं नवममपि च गुरुसमयकृतं दीर्घं चान्त्यं चाष्टममन्यत् लघुविरचितमिह चरणविधौ वृत्ते ज्ञेया जातिरपीयं श्रुतिसुखविरचितयति विभवा क्रौञ्जानाम्ना छन्दसि चोक्ता द्विजगणमुनिगणपरिपठिता एष चन्द्रो निर्मलज्योत्स्नो विधूय घनमसितपटनिभं लोकानन्दो लोकप्रदीप उडुगणग्रहगणसमनुगतः प्रासादानां कारयन् सितपटनिवसनमिव विपुलं लोकालोकं रञ्जयन् विचरति वरतनुगगनतले आद्यचतुर्थं पञ्चमषष्ठं नवमदशममथ निधनगतं ये च ततोऽन्ये तेषु लघुत्वं यदि भवति च चरणगतिविधौ सा विकृति स्यात् पुष्पसमृद्धा द्विजगणमुनिगणपरिपठिता नाम विकल्पवृत्तकृता वै बुधजनबहुमतपदनियमा पुष्पवितानमुद्धून्वन् रव इव द्रुतगतिरभिपतितः प्रस्खलन् मेघतटेषु तरुषु च जनयति भयमतुलम् ऊर्मिसहस्रमुद्धून्वन् सरसक्षुभितः सलिलकलकलो भीमनिनादश्चण्डप्रवाही विचरति वरतनुसुखपवनः अन्त्यं च पञ्चमं षष्ठं सप्तमं दशमं परं वृत्ते संकृतिसज्ञे तु सम्भ्रान्तानामतो यथा किरणसहस्रं विकिरन् स्फटिकमणिरुचिरधवलनिभः कुमुदवनानि बोधयन् कुमुददलनिकरसदृशवपुः ग्रहगणबन्धुर्लोकप्रदीप उडुगणग्रहगणसमनुगत उदयति चन्द्रो रोहिणीकान्तो नवशरदि मुदितसुखजनः आद्यमन्त्यं चतुर्थं च सप्तमं दशमं तथा गुरुण्येकादशं चैव संकृतौ वृत्तसंश्रयं लघून्यन्यानि शेषाणि
पादे यस्मिन् भवन्ति तु तज्ज्ञेयं शीर्षकं तज्ञैः स्खलितं नाम तु यथा वातसमुद्धतवीचितरङ्ग स्फटिकमणिनिकररुचिरजलो वीचिपरम्बरघोरनिनाद पडुपवनलुलितविहगकुल मीनकुलाकुलभीमतरङ्ग क्षुभितघननिवहः सदृशरवस् तुङ्गमहीधरवारनिरुद्धो रुषित इव सपदि सलिलनिधैः अष्टावादौ दीर्घाणि स्युर्यदि च पुनरपि हि भवति बहुलघुगणो भूयश्चान्ते दीर्घं त्वेकं यदि भवति च पदि पदि पुनरपि च तथा मत्ता क्रीडा विद्युन्मालेत्यपि च विविधकविभिरपि बहुभिरुदिता नाम्ना छन्दो वृत्ते देवीत्यभिकृति गतिविधिषु च नियतमभिहिता एष मेघशैलाभोगोशनिमुरज पटुपटहरवसमरवो नानाविद्युद्योगालोको घनपडलनिचयजलधरसमनुगत नानावर्णस्थो योद्गारी चरितधवलखगविचरितकुसुमप्रभः सञ्छादयन् लोकं यातो गिरिनिवहसहितः शुभसलिलः पञ्चमं द्वादशं चैव दीर्घमन्त्यं त्रयोदशम् उल्कृत्यां तु भवेत् पादे वृत्तं वेगवती यथा गगनतलाङ्गनमभिरोहन् उडुगणग्रहगणसमनुगतो युवतिजनानतत्सुरुचितरूपः सुखितदयितजनमदनकर किरणसहस्रसुविरचितबन्धो रजतगिरिशिखरसदृशवपुः उदयति सम्प्रत्याशु जगद्दीपः कुमुदवनरुचिरविमलकरः एता ह्यष्टौ बुधैज्ञेया शीर्षकाणां तु जातयः पुनर्नर्कुडकानां तु सम्प्रवक्ष्यामि लक्षणम् अष्टौ नर्कुडकानां तु विज्ञेया जातयो बुधैः दर्शनं लक्षणं त्वासां नामानि च निबोधत रथोत्तरं बुद्बुदकं मुद्गतं वंशपत्रकं मिताक्षरा केतुमती हंसास्यं तोटकं तथा प्रथमं च तृतीयं च सप्तमं नवमान्त्यके गुरुनित्रैष्टुभे यत्र नर्कुडं तद्रथोत्तरम् एषा कमलगर्भगेः रेणुपिञ्जरितचारुगात्री शारदे मदकलोपकूजिता हिन्दति सरोवरे षट्पदी पञ्चमं सप्तमं चैव नैधनं च गुरुण्यथा पादे तु बृहती संस्थे यत्र बुद्बुदकं यथा तडिद्गुणबन्धबद्धः सितखगपङ्क्तिशोभितः नभसि गजः समुद्गतो विचरत्येष मेघः तृतीयं पञ्चमं चैव नवमेकादशी तथा
द्वादशं षोडशं चैव चतुर्दशमथापि च यस्मिन्नष्टिकृते पादे गुरूण्येतानि सर्वशः छन्दोज्ञैर्ज्ञेयमेतत्तु नर्कुडं ह्युद्गतं यथा वनखण्डकं जहाति कौशिको वायसाहतो भयभीतो भजति पादपं दीनदीनः तरुकोडरं वसति साम्प्रतं लोलनेत्रकः समभिद्रुतो निशिचरोऽयमेति शोभितः यत्र चतुर्थषष्टदशमैः प्रथमनिधनगैर्भूषितमक्षरैर्गुरुकृतैः श्रवणसुखकरैः तत्खलु वंशपत्रपतितं मुनिगणगदितं नर्कुडगं वदन्ति नियमादुपथ्यति रचितम् चूतवनं प्रफुल्लतिलकं कुरवगसहितं चार्वशोगसालकलितं कुसुमसमुदितं माधवकाननं युवति जनमदजननं हिन्दति कोकिलाफलरसासवमधुररवा तृतीयं पञ्चमं चैव नवमं नैथनं तथा गुरूण्येतानि पादे तु यत्र सा प्रमिताक्षरा कमलाकरेषु भ्रान्त्वाचिरं भ्रमरीमुखासवपिपासुः मधुभूषितं सुरभिचूतवनं परिहिन्दति तः सुतनुषट्पदकः तृतीयपञ्चमान्त्यानि प्रथमं स चतुर्थकं षष्ठां च नैधने चाध गुरुनिध्वजिनी यथा विलसति या कमलशण्डे पुष्पसुगन्धके कुसुमलुब्धा त्वरितनप्रपीतमधुमत्ता षट्पटिकाकुलं समुपयाति दशमं सप्तमं षष्ठं चतुर्थं तृतीयकं गुरूणि निधनं चैव हंसास्यं जगति गतम् दिव्यहंसावसन्ते सलिलाशये कुसुमासादल्लुब्धा कमलाकरी नलिनीपत्रमध्ये परिहिन्दिता गमनाया सखिन्ना भ्रमरावली यदि चान्त्यतृतीयकषष्ठगतिर्नवमेन च भूषितमेवमिदं गुरुभिः सततं त्विह तत्खटितं ननु तोटकमेव हि नर्कुटकम् रमणीरहितो रजनी विरमे गगनागने खगकौशिकः अनुवायसैर्विघट्टितः परिमण्डति कोटरं सुखितम् एतासु जातयः प्रोक्ता नर्कुडानां समासतः इति भारतीये नाट्यशास्त्रे ध्रुवावितिः नाम 32 अध्यायस्य 4. भागः समाप्तः। धन्यवादः।